अथ श्री यमाष्टकम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो
यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्।
येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहं। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहं। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहं। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्मतेजसा
यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां
विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा
धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्।
स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्सेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्सेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्सेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तस्य कृतो विश्वे सर्वेषां जीविनां परं
कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इति तं प्रणमाम्यहम्। येनां तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं। यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यं मित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्।
इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते।